अथ विंशः सर्गः। सतां पतिव्रतां दीनां निरानन्दां तपस्विनीं साकारैर्मधुरैर्वाक्यैर्न्यदर्शयत रावणः। मां दृष्ट्वा नागनासोरुगूहमानास्तनोदरम् अदर्शनमिवात्मानं भयान्नेतुं त्वमिच्छसि। कामये त्वां विशालाक्षि बहुमन्यस्व मां प्रिये। सर्वाङ्गगुणसम्पन्ने सर्वलोकमनोहरे नेह केचिन्मनुष्याय राक्षसाः कामरूपिणः। व्यपसर्पतु ते सीते भयं मत्तः समुत्थितं स्वधर्मो रक्षसां भीरु सर्वथैव न संशयः। गमनं वा परस्त्रीणां हरणं सम्प्रमथ्य वा एवं चैतदकामां तु न त्वां स्प्रक्ष्यामि मैथिली। कामं कामः शरीरे मे यथा कामं प्रवर्ततां ते विनेह भयं कार्यं मयि विश्वसि हि प्रिये। प्रणयस्व च तत्त्वेन मैवं भूशोकलालसा एकवेणीधराशय्या ध्यानं मलिनमम्बरम् अस्थानेऽप्युपवासश्च नैतान्यौपैकानि ते। विचित्राणि च माल्यानि चन्दनान्यगरूणि च विविधानि च वासांसि दिव्यान्याभरणानि च महार्घाणि च पादानि शयनान्यासनानि च। गीतं नृत्तं च वाद्यं च लभ मां प्राप्य मैथिली। स्त्रीरत्नमसि मैवं भूः कुरु गात्रेषु भूषणं मां प्राप्य हि कथं नु स्यास्त्वमनर्हासु विग्रहे। इदं ते चारु संजातं यौवनं ह्यतिवर्तते यदतीतं पुनर्नैति स्रोतः शीघ्रमपामिव। त्वां कृत्वोपरतो मन्ये रूपकर्ता स विश्वसृट् न हि रूपोपमा त्वन्या तवास्ति शुभदर्शने। त्वां समासाद्य वैदेहि रूपयौवनशालिनीं कः पुमानति वर्तेत साक्षादपि पितामहः। यद्यत्पश्यामि ते गात्रं शीतांशुसदृशानने तस्मिंस्तस्मिन् पृथुश्रोणि चक्षुर्मम निबध्यते। भवमैथिलीभार्या मे मोहमेनं विसर्जय। बह्वीनामुत्तमस्त्रीणां ममाग्रमहिषी भव। लोकेभ्यो यानि रत्नानि सम्प्रमथ्याहृतानि वै तानि मे भीरु सर्वाणि राज्यं चैतदहं च ते। विजित्य पृथिवीं सर्वां नानानगरमालिनीं जनकाय प्रदास्यामि तव हेतोर्विलासिनि। नेह पश्यामि लोकेऽन्यं यो मे प्रतिबलो भवेत्। पश्य मेषु महद्वीर्यम् अप्रतिद्वन्द्वमाघवे। असकृत्संयुगे भग्ना मया विवृतितध्वजाः अशक्ताः प्रत्यनीकेषु स्थातुं मम सुरासुराः। इच्छया क्रियतामद्य प्रतिकर्म तवोत्तमम् सप्रभाण्यवसज्यन्तां तवाङ्गे भूषणानि च। साधु पश्यामि ते रूपं संयुक्तं प्रतिकर्मणा प्रतिकर्माभिसंयुक्ता दाक्षिण्येन वरानने। भुङ्क्ष्व भोगान्यथा कामं पिब भीरुरमस्व च यथेष्टं च प्रयच्छत्वं पृथिवीं वा धनानि च। रमस्व मयि विस्रब्धा धृष्टमाज्ञापयस्व च। मत्प्रसादाल्ललन्त्याश्च ललन्तां बान्धवास्तव ऋद्धिं ममानुपश्यत्वं श्रियं भद्रे यशश्च मे। किं करिष्यसि रामेण सुभगे चीरवाससा। निक्षिप्तविजयो रामो गतश्रीर्वनगोचरः व्रती स्थण्डिलशाजी च शङ्के जीवति वा न वा। न हि वैदेहि रामस्त्वां द्रष्टुं वाप्युपलप्स्यते। पुरो बलाकैरसितैर्मेघैर्ज्योत्स्नामिवावृता न चापि मम हस्तात्त्वां प्राप्तुमर्हति राघवः। हिरण्यकशिपुः कीर्तिम् इन्द्रहस्तगतामिव। चारुस्मिते चारुदति चारुनेत्रे विलासिनि मनोहरसि मे भीरुसुपर्णः पन्नगम् यथा। क्लिष्टकौशेयवसनां तन्वीमप्यनलङ्कृताम् त्वां दृष्ट्वा स्वेडुदारेषु रतिं नोपलभाम्यहम्। अन्तःपुरनिवासिन्यः स्त्रियं सर्वगुणान्विताः यावत्यो मम सर्वासाम् ऐश्वर्यं कुरु जानकी। मम ह्यसितकेशान्ते त्रैलोक्यप्रवरा स्त्रियः
तास्त्वां परिचरिष्यन्ति श्रियमप्सरसो यथा यानि वैश्रवणे सुभ्रू रत्नानि च धनानि च तानि लोकांश्च सुश्रोणि मां च भुङ्क्ष्व यथा सुखम् न रामस्तपसा देवी न बलेन न विक्रमैः न धनेन मया तुल्यः तेजसा यशसापि वा पिब विहर रमस्व भुङ्क्ष्व भोगान् धननिचयं प्रदिशामि मेदिनीं च मयि लललने यथा सुखं त्वं त्वयि च समेत्य ललं तु बान्धवास्ते कुसुमिततरुजालसन्ततानि भ्रमरयुतानि समुद्रतीरजानि कनकविमलहारभूषिताङ्गि विहर मया सह भीरुकाननानि ॐ इत्यार्षे श्रीमद्रावायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे प्रणयप्रार्थना नाम विंशः सर्गः ॐ